श्रीभैरवोवाच ब्रह्मादयस्तुतिशतैरपि सूक्ष्मरूपं जानन्ति नैव जगदादिमनादिमूर्तिम् तस्मादमुकुचरतां नवकुङ्कुमास्यां स्थूलास्तु वे सकलवं वै मातृभूताम् सद्यः समुद्यतसहस्र दिवाकराभां विद्याक्षसूत्रवरदाभयचिह्नहस्ता नेत्रोत्पलैस्त्रिभिरलङ्कृतवक्त्रपद्मा त्वां तारहाररुचिरां त्रिपुरां भजामः सिन्दूरपूररुचिरां कुचभारनम्रां जन्मान्तरेषु कृतपुण्यफलैकगम्यां अन्योन्यभेदकलहाकुलमानभेदै जानन्ति किञ्जडधियस्तव रूपमन्ये स्थूलां वदन्ति मुनयः श्रुतयो गृह्णन्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानि मन्यामहे वयमपारकृपाम्बुराशिम् चन्द्रावतौ सकलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्ति त्वां पुस्तकं जपपदीममृतागकुम्भां व्याख्यां च हस्तकमले ददतीं त्रिनेत्रां शम्भुस्त्वमद्रितनया कलिताधभागो विष्णुस्त्वमम्ब कमलापरिणतदेहः पद्मोद्भवस्त्वमसि वागधिवासभूमि तेषां क्रियाश्च जगति त्रिपुरे त्वमेव आश्रित्य वा भवां चतुरः परादि भावान् पदातु विदितान् समुदारयन्ति कालादिभिश्च करणैः परदेवतां त्वां संविन्महीं हृदि कदापि न विस्मरामि आकुञ्च वायुमभिजित्य च वैरिषट्कम् आलोक्य निश्चलधिया निजनासिकाग्रा ध्यायन्ति मूर्ध्निकलितेन्दुकलावतंसं त्वद्रूपमम्ब कृतिनस्तरुणाकमित्रम् त्वं प्राप्य मन्मथलिपूर्वपुर्गर्भभागं सृष्टिं करोषि जगतामिति वेदवादः सत्यं तदत्रितनये जगदेकमातः नो चेदशेष जगतः स्थितिरेव न स्यात् पूजां विधाय कुसुमैः सुरपादपानां पीठे तवाम्ब कनकाचलकन्दरेषु गायन्ति सिद्धवनिता सह किन्नरीभिः रास्वादितामृतरसारुणपद्मनेत्रा विद्युद्विलासवपुषः श्रियमावहन्ति यान्ति मुमान् स्वभवनात् शिवराजधानी सौन्दर्यमार्गकमलानि चकासयन्ति देवीं भजेत परमामृतसिद्धगात्राम् आनन्दजन्म भवनं भवनं श्रुतीनां चैतन्यमात्रतनुमं तवाश्रयामि ब्रह्मेश विष्णुभिरुपासितपादपद्मं सौभाग्यजन्म वसतिं त्रिपुरे यथावत् सर्वार्थभाविर्भुवनं सृजतीन्दुरूपात् या तद्बिभर्ति पुनरर्कतनुस्वशक्त्या ब्रह्मात्मिका हरति तं सकलं युगान्ते तां शारदां मनसि जातु न विस्मरामि नारायणीति नरकार्णवतारिणीति गौरीति खेदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामग्रिराजतनये विबुधा पदन्ति ब्रह्मादयस्तुतिशतैरपि सूक्ष्मरूपं जानन्ति नैव जगदादिमनादिमूर्तिम् तस्मादमुकुचरतां नवकुङ्कुमास्यां स्थूलास्तु वे सकलवं वै मातृभूताम् सद्यः समुद्यतसहस्र दिवाकराभां विद्याक्षसूत्रवरदाभयचिह्नहस्ता नेत्रोत्पलैस्त्रिभिरलङ्कृतवक्त्रपद्मा त्वां तारहाररुचिरां त्रिपुरां भजामः सिन्दूरपूररुचिरां
कुचभारनम्रा जन्मान्तरेषु कृतपुण्यफलैकगम्या अन्योन्यभेदकलहातुलमानभेदै जानन्ति किञ्जडधियस्तव रूपमन्ये स्थूलां वदन्ति मुनयः श्रुतयो गृह्णन्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानि मन्यामहे वयमपार कृपाम्बुराशिम् चन्द्रावतंसकलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्ति त्वां पुस्तकं च पपटीममृतागकुम्भां व्याख्यां च हस्तकमले ददतीं त्रिनेत्रां शम्भुस्त्वमद्रितनया कलिताधभागो विष्णुस्त्वमम्ब कमलापरिणद्धदेहः पद्मोद्भवस्त्वमसि वागदिवासभूमि दशां क्रियाश्च जगति त्रिपुरे त्वमेव आश्रित्य माधव भवांश्चतुरः परादि भावान् पदातु विदितान् समुदारयन्ति कालादिभिश्च करणैः परदेवतां त्वां संविन्महीं हृदि कदापि न विस्मरामि आकुञ्च वायुमभिजित्य च वैरिषट्कम् आलोक्य निश्चलधियानि जनासिकाग्रा ध्यायन्ति मूर्ध्निकलितेन्दुकलावतंसं त्वद्रूपमम्ब कृतिनस्तरुणार्कमित्रम् त्वं प्राप्य मन्मथरिपूर्वपुर्गर्धभागं सृष्टिं करोषि जगतामिति वेदवादः सत्यं तदत्रितनये जगदेकमातः नो चेदशेषजगतः स्थितिरेव न स्यात् पूजां विधाय कुसुमैः सुरपादपानां पीठे तवाम्ब कनकाचलकन्दरेषु गायन्ति सिद्धवनिताः सह किन्नरीभिः रास्वादितामृतरसारुणपद्मनेत्रा विद्युद्विलासवपुषः श्रियमावहन्ति यान्ति मुमान् स्वभवनात् शिवराजधानी सौन्दर्यमार्गकमलानि चकासयन्ति देवीं भजेत परमामृतसिद्धगात्राम् आनन्दजन्म भवनं भवनं श्रुतीनां चैतन्यमात्रतनुमं तवाश्रयामि ब्रह्मेश विष्णुभिरुपासितपादपद्मं सौभाग्यजन्म वसतिं त्रिपुरे यथावत् सर्वार्थभावि भुवनं सृजतीन्दुरूपात् या तद्बिभर्ति पुनरर्कतनुस्वशक्त्या ब्रह्मात्मिका हरति तं सकलं युगान्ते तां शारदां मनसि जातु न विस्मरामि नारायणीति नरकार्णवतारिणीति गौरीति खेदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामग्रिराजतनये विबुधा पदन्ति ब्रह्मादयस्तुतिशतैरपि सूक्ष्मरूपं जानन्ति नैव जगदादिमनादिमूर्तिम् तस्मादमुकुचलतां नवकुङ्कुमास्यां स्थूलास्तु मे सकलवं वयमातृभूताम् सद्यः समुद्यतसहस्र दिवाकराभाम् विद्याक्षसूत्रवरदाभयचिह्नहस्ता नेत्रोत्पलैस्त्रिविरलङ्कृतवक्त्रपद्माम् त्वां तारहाररुचिरां त्रिपुरां भजामः सिन्दूरपूर्णरुचिरां कुचभारनम्रां जन्मान्तरेषु कृतपुण्यफलैकगम्याम् अन्योन्यभेदकलहातुलमानभेदै जानन्ति किञ्जडधियस्तव रूपमन्ये स्थूलां वदन्ति मुनयः श्रुतयो गृह्णन्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानि मन्यामहे वयमपार कृपाम्बुराशिम् चन्द्रावतंसकलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्ति त्वां पुस्तकं च पपटीममृतागकुम्भां
व्याख्यां च हस्तकमले ददतिं त्रिनेत्राम् शम्भुस्त्वमद्रितनया कलिताधभागो विष्णुस्त्वमम्ब कमलापरिणतदेहः पद्मोद्भवस्त्वमसि वागदिवासभूमि तेषां क्रियाश्च जगति त्रिपुरे त्वमेव आश्रित्य माधव भवांश्च चतुरः परादि भावान् पदात् विदितान् समुदारयन्ति कालादिभिश्च करणैः परदेवतां त्वां संविन्महीं हृदि कदापि न विस्मरामि आकुञ्च वायुमभिजित्य च वैरिषट्कम् आलोक्य निश्चलधिया निजनासिकाग्रा ध्यायन्ति मूर्ध्निकलितेन्दुकलावतंसम् त्वद्रूपमम्ब कृतिनस्तरुणार्कमित्रम् त्वं प्राप्य मन्मथरिपूर्वपुर्गर्भभागम् सृष्टिं करोषि जगतामिति वेदवादः सत्यं तदत्रितनये जगदेकमातः नो चेदशेष जगतः स्थितिरेव न स्यात् पूजां विधाय कुसुमैः सुरपादपानां पीठे तवाम्ब कनकाचलकन्दरेषु गायन्ति सिद्धवनिताः सह किन्नरीभिः रास्वादितामृतरसारुणपद्मनेत्राः विद्युद्विलासवपुषः श्रियमावहन्ति यान्ति मुमान् स्वभवनात् शिवराजधानी सौन्दर्यमार्गकमलानि चकासयन्ति देवीं भजेत परमामृतसिद्धगात्राम् आनन्दजन्म भवनं भवनं श्रुतीनां चैतन्यमात्रतनुमम्ब तवाश्रयामि ब्रह्मेश विष्णुभिरुपासितपादपद्मं सौभाग्यजन्म वसतिं त्रिपुरे यथावत् सर्वार्थभाविभुवनं सृजतीन्दुरूपात् या तद्बिभर्ति पुनरर्कतनुस्वशक्त्या ब्रह्मात्मिका हरति तं सकलं युगान्ते तां शारदां मनसि जातु न विस्मरामि नारायणीति नरकार्णवतारिणीति गौरीति खेदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामग्रिराजतनये विबुधा पदन्ति जगन्मातृश्लोके द्वादशविक्रमात् त्वामानुपात्य वाक्सिद्धिं प्राप्नुयुस्ते परां श्रियम् इति ते कथितं देवि पञ्चाङ्गं भैरवीमयं गुह्यात् गोप्यतमं गोप्यं गोपनीयं स्वयोनिवत् इति श्रीरुद्रयामले उमामहेश्वर संवादे पञ्चाङ्गखण्डनिरूपणे श्रीभैरवीस्तोत्रम्।